इतः पूर्वं व्रीहिभिर्यजेत इति शास्त्रं किमर्थम् इत्युक्ते व्रीहिनियमार्थम् इति उक्तं। प्रकृतिद्रव्यतया व्रीहिनियमार्थम् इति पूर्वमुक्तमासीत्। इदानीं सः नियमः प्रकृतिद्रव्यतया व्रीहिनियमः अन्यतः लभ्यते। किं तदेव खलु व्रीहिभिर्यजेत इति वाक्यस्य। इदानीं पूर्वं किमुक्तमासीत्? नन्वस्त्वेवम् इत्यतः पूर्वं यावत् किमासीत्? व्रीहिभिर्यजेत इति विधिरेव नियमार्थः भवति, प्रकृतिद्रव्यनियमार्थः भवति इति उक्तम्। इदानीं किमुच्यमानमस्ति? संस्कारविधिभिरेव प्रकृतिद्रव्यनियमे सिद्धे व्रीहिभिर्यजेत इति विधिः किमर्थः? यवेषु प्रोक्षणप्रापणार्थः इति इदानीम् उक्तं। तर्हि एवं अवघातादीनां नियमार्थः इति। येषां संस्काराणां पाक्षिकी प्राप्तिः तेषां नियमार्थः, येषां संस्काराणाम् अप्राप्तिः तेषां प्रापणार्थः इति कृत्वा अन्यलभ्यनियमपूर्वक प्राप्तौ अन्यलभ्यनियमपूर्वकनियमे च इदम् उदाहरणं भवति। व्रीहिभिर्यजेत इति इदम् उदाहरणं भवति, न तु साक्षात् नियमविधित्वे। साक्षात् नियमत्वे इदम् उदाहरणं नास्ति इति उक्तम्। एवञ्च यद्यपि व्रीहिशास्त्रं व्रीहिनियमार्थं न स्यात् तथापि तस्य प्रयोजनं तु अस्ति, वैयर्थ्यं नास्ति। किं? तस्य अन्यलभ्यत्वात् नियमार्थं न स्यात्। कुतः नियमार्थं न स्यात्? तस्य नियमस्य अन्यलभ्यत्वात्। तथापि अन्यलभ्यनियमद्वारा यवेषु प्रोक्षणादिप्राप्त्यर्थम् अवहननादिनियमार्थं च स्यात् इति अनन्तरप्रदर्शनीययोः अन्यलभ्यनियममूलकप्राप्त्यन्यलभ्यनियममूलकनियमयोः इदम् उदाहरणं भविष्यति। इदानीम् उदाहरणेषु कस्य उदाहरणस्य प्रसङ्गः? अन्यलभ्यप्राप्तिपूर्वकपरिसङ्ख्यायाः उदाहरणम् इति आरब्धम्। अन्यलभ्यप्राप्तिपूर्वकप्राप्तेः उदाहरणं दत्तम्, अन्यलभ्यप्राप्तिपूर्वकनियमस्य उदाहरणं दत्तम्, अन्यलभ्यप्राप्तिपूर्वकपरिसङ्ख्यायाः उदाहरणविचारः इदानीं प्रचलति। तन्मध्ये तादृशम् उदाहरणं भवति कपालेषु श्रपयति इति उदाहरणम्। अन्यलभ्यप्राप्तिमूलकपरिसङ्ख्या इयं भवति इति उदाहरणं दत्तम्। इदं तु उदाहरणं सम्यगिति अङ्गीकृतम्। अन्यलभ्यप्राप्तिमूलकपरिसङ्ख्यायाः इदम् उदाहरणम् अस्तु, परन्तु व्रीहिभिर्यजेत इत्यस्य नियमरूपं यत् प्रयोजनं दर्शितं तन्न सम्भवति। व्रीहिभिर्यजेत इत्यस्य वैयर्थ्यं नास्ति, प्रयोजनमस्ति। किं प्रयोजनमिति चेत् नियमः तु अन्यलभ्यः अस्ति, अतः प्राप्तिः अन्यलभ्यनियमपूर्वकनियमश्च प्रयोजनम् इति। ननु नैतदपि युक्तम्। व्रीहिशास्त्रप्रवृत्त्यधीनव्रीहिपदगता पूर्वीयत्वलक्षणाभावेऽपि यवसाधारण्यलाभसम्भवात्। प्रवृत्त्यधीना इयं लक्षणा व्रीहिपदगता पूर्वीयत्वलक्षणा नास्ति चेदपि इयं लक्षणा कथञ्चित् लभ्यते इत्यर्थः। व्रीहिशास्त्रप्रवृत्त्यधीना लक्षणा नास्ति चेदपि अपूर्वीयत्वलक्षणाभावेऽपि यवसाधारण्यलाभः सम्भवति। कथं? द्वितीयाश्रुत्या प्रोक्षणावहननादिसाध्यत्वेन श्रुतानां व्रीहीणां प्राक्सिद्धेन रूपेण तत्साध्यत्वासम्भवात् तत्तत्क्रियाजन्य दृष्टादृष्टसंस्कारविशिष्टतया तत्साध्यत्वसम्भवेऽपि तावता फलपर्यवसानाभावात् अनर्थक्यापत्तेः। द्वितीयाश्रुत्या व्रीहीन् प्रोक्षति व्रीहीन् अवहन्ति इति श्रुता या द्वितीया अस्ति तया द्वितीयाश्रुत्या किम् अवगम्यते? व्रीहीणां साध्यत्वम् अवगम्यते। प्रोक्षणावहननादिसाध्यत्वेन श्रुतानां व्रीहीणां प्राक्सिद्धेन स्वरूपेण तत्साध्यत्वासम्भवात्। प्राक्सिद्धं यत् स्वरूपं तेषां व्रीहिस्वरूपं, तेन रूपेण तेषां तत्साध्यत्वं
प्रोक्षणादिसाध्यत्वं न सम्भवति। प्रोक्षणेन व्रीहीन् भावयेत्, अवहननेन व्रीहीन् भावयेत्, एवं रूपेण वाक्यार्थं वक्तुं न शक्नुमः। व्रीहयस्तु प्रोक्षणं विनापि सिद्धा एव सन्ति। तर्हि किं वक्तव्यं? तत्तत्क्रियाजन्य दृष्टादृष्टसंस्कारविशिष्टतया तत्साध्यत्वसम्भवेऽपि। तत्तत्क्रियाजन्य दृष्टादृष्टसंस्कारविशिष्टान् व्रीहीन् भावयेत् इत्युक्ते अवहननेन वितुषान् व्रीहीन् भावयेत्, प्रोक्षणेन जलसंयुक्तान् व्रीहीन् भावयेत् इति एवं किमपि वक्तव्यम्। अथवा प्रोक्षणेन जलसंयोगः इति न, जलसंयोगस्तु प्रोक्षणमेव, अथवा जलसंयोगानुकूलव्यापारः प्रोक्षणम् इति यदि वदामः तदानीं किं भवति? व्रीहिराशौ कासुचित् व्रीहिव्यक्तिषु प्रोक्षणं कुर्मः, जलसंस्पर्शः सर्वासु व्रीहिषु भवति चेत् क्लेदनमेव भविष्यति। अतः सर्वत्र तु जलसंयोगरूपं फलं न जातं खलु इति भवति। तदानीं किं भवति? जलसंयुक्तान् वा जलसंयुक्तसंयुक्तान् वा भावयेत् इति किमपि वक्तव्यं भवति। अथवा तद्राशौ जलसंयोगेन किञ्चित् अदृष्टं जायते इति मत्वा अदृष्टसंस्कारविशिष्टान् व्रीहीन् भावयेत् इति यदि वाक्यार्थं वर्णयामः, तावतापि किमर्थम् इदं प्रोक्षणं, किमर्थम् अवहननम् इति आकाङ्क्षा न शाम्यते। वैतुष्यार्थमस्तु। किमर्थम् अनेन वैतुष्यं सम्पादनीयं? किमर्थम् एवम् अदृष्टसंस्कारः व्रीहिषु सम्पादनीयः? अदृष्टार्थम् इति चेत् प्रोक्षणं किमर्थम् इति आकाङ्क्षा निवृत्ता, परन्तु अग्रे तद् अदृष्टं किमर्थम् इति आकाङ्क्षा अस्ति खलु, तस्मात् इयमपि आकाङ्क्षा भवति। तादृशादृष्टसाधनभूतं प्रोक्षणमपि किमर्थम् इति पुनः वैयर्थ्यशङ्का अस्त्येव। तत्साध्यत्व दृष्टादृष्टसंस्कारविशिष्टतया तत्साध्यत्वसम्भवेऽपि, प्रोक्षणादिसाध्यत्वसम्भवेऽपि तावता फलपर्यवसानाभावात् तावता इदं प्रोक्षणादिकं फले पर्यवस्यति इति नास्ति, स्वर्गादिफले पर्यवस्यति इति नास्ति, अथवा इष्टे कस्मिंश्चित् फले पर्यवस्यति इति नास्ति। अतः अनर्थक्यापत्तेः फलपर्यवसायिनो रूपान्तरस्य च प्रोक्षणादिसाध्यतार्हस्य व्रीहिषु अनुपस्थितेः। अनर्थक्यापत्तेः इत्यत्र वाक्यं न समाप्तम् इति प्रतीयते, अतिदीर्घं वाक्यं भवति इदम्। फलपर्यवसायिनः रूपान्तरस्य च प्रोक्षणादिसाध्यतार्हस्य यच्च अन्यद्रूपं फलपर्यवसायी भवेत्, नाम यदुत्तरम् अस्माकं फलाकाङ्क्षा न स्यात्, तादृशार्थसाधनत्वरूपमेव फलपर्यवसायिरूपम् इति वक्तुं शक्यते। तादृशस्य च रूपान्तरस्य प्रोक्षणादिसाध्यतार्हस्य, प्रोक्षणादिना तादृशं रूपं साधनीयम् इति वक्तव्यं। तादृशं रूपम् इति न तादृशस्य रूपस्य ज्ञापकं किमपि प्रमाणं नास्ति। साध्यतार्हस्य व्रीहिषु अनुपस्थितेः प्रोक्षणादिभ्य एव स्वतन्त्रफलकल्पना गौरवापत्तेः। मास्तु प्रोक्षणादीनाम् अर्थकर्मत्वं कल्पयामः इति चेत् गौरवं भवति। श्रुतविनियोगभङ्गापत्तेश्च, श्रुतः यः विनियोगः व्रीह्युद्देशेन प्रोक्षणविनियोगः इति इदं भज्यते। प्रोक्षणमेव स्वतन्त्रफलं साधयति इति चेत् व्रीहीणां प्रोक्षणार्थत्वं स्यात्, न तु प्रोक्षणस्य व्रीह्यर्थत्वम् इति कृत्वा श्रुतः यः द्वितीयया श्रुतः यः विनियोगः, ज्ञातः विनियोगः, सः भज्यते तद्भङ्गापत्तेः। तत्रापि विरामः न, अर्धविराम एव दातव्यः। प्रोक्षणादिसाध्यत्वनिर्वाहार्थमेव संस्कृतानां व्रीहीणां श्रपणविद्याक्षिप्तप्रकृत्युपादानापेक्षित प्रकृतिद्रव्यतया अन्वयः कल्प्यते। इदानीं वाक्यं समाप्तम्। प्रोक्षणादिसाध्यत्वनिर्वाहार्थं संस्कृतानां व्रीहीणां श्रपणविद्याक्षिप्तं यत् प्रकृत्युपादानं तदपेक्षितं यत् प्रकृतिद्रव्यं तादृशप्रकृतिद्रव्यत्वेन रूपेण अन्वयः कल्प्यते इति। एतावतापि तन्निर्वाहः कथं स्यात्?
इदानीं तादृश श्रपणविधिना आक्षिप्तं यद् उपादानं प्रकृत्युपादानं तादृशोपादाने उपादेयप्रकृतित्वेन रूपेण व्रीहीणाम् अन्वयः कल्पनीयः इति सिद्धं। यदि एतावतापि कथं तन्निर्वाहः कथं स्यात् इत्युक्ते कस्य निर्वाहः? व्रीहीणां साध्यत्वस्य निर्वाहः इति। यदि कल्प्यमानपुरोडाशप्रकृतिभावलभ्यापूर्वसाधनत्वाकारेण व्रीहीणां प्रोक्षणादिसाध्यत्वम् इत्येतावत्पर्यन्तं न कल्प्येत। तत्तु वयं प्रोक्षणादिसाध्यत्वनिर्वाहार्थम् एतेषां किं कल्पितवन्तः? साधनत्वं कल्पितवन्तः। एते प्रोक्षितानां व्रीहीणां श्रपणविद्याक्षिप्तोपादानकप्रकृतिद्रव्यत्वं कल्पितवन्तः। परन्तु तेन रूपेण उद्देश्यत्वं पुनः अत्र न स्वीकुर्मः। यदि व्रीहीन् प्रोक्षति इत्यादौ तर्हि तावतापि आनर्थक्यपरिहारो न भविष्यति इत्यतः तेन रूपेण उद्देश्यतापि सिद्ध्यति इति वक्तव्यम्। एतावतापि तन्निर्वाहः कथं स्यात्? व्रीह्याद्युद्देशेन प्रोक्षणादिविधानस्य निर्वाहः कथं स्यात्? संस्कारकर्मत्वेन प्रोक्षणादिविधानस्य निर्वाहः कथं स्यात्? यदि कल्प्यमानपुरोडाशप्रकृतिभावलभ्यापूर्वसाधनत्वाकारेण व्रीहीणां प्रोक्षणादिसाध्यत्वम् इत्येतावत्पर्यन्तं न कल्प्येत। अतः इदमपि लब्धमेव, प्रोक्षणादिविधिभिरेव लब्धम् इति। तथा कल्पने च प्रोक्षणादीनां व्यवसाधारण्यं तत एव लभ्यते, संस्कारविधिभिरेव लभ्यते। इयान्स्तु विशेषः। व्रीहिशास्त्रप्रवृत्तौ लक्षितापूर्वसाधनत्वेन यवसाधारण्यम् इति। एतावत्पर्यन्तं पूर्वं या आशंका अस्माकमासीत् सा परिहृता। कथं स्वरूपेण साध्यत्वं वयं वक्तुं शक्नुमः? व्रीहिभिर्यजेत इति विधिर्नास्ति चेदपि कथञ्चित् अपूर्वसाधनत्वं लभ्यते एव, तेनैव आकारेण अत्र उद्देश्यत्वं वक्तव्यम् इति तदङ्गीकृतम्। परन्तु इतः कश्चन विशेषः निरूप्यते। व्रीहिभिर्यजेत इत्यतः अपूर्वसाधनत्वं ज्ञातं चेत् अत्र उद्देश्यतावच्छेदके व्रीहित्वविवक्षा न भवति। संस्कारविध्यन्यथानुपपत्या यागसाधनत्वं कल्पयित्वा अपूर्वसाधनत्वं कल्पयित्वा संस्कारविध्यन्यथानुपपत्या सिद्ध अपूर्वसाधनत्वाकारेण उद्देश्यता चेत् संस्कारविधिषु व्रीहित्वस्यापि विवक्षा भविष्यति, तेन यवसाधारण्यं न स्यात्। अतः व्रीहिभिर्यजेत इति अयं विधिः यवसाधारण्यसिद्ध्यर्थो भवति इति इदानीं निरूपणीयमस्ति। तत् कथम् इति पश्यामः। तत्र अत्यन्तं सूक्ष्मः भेदः कथं निरूप्यते इति चिन्तनीयम्। इयान्स्तु विशेषः। व्रीहिशास्त्रप्रवृत्तौ लक्षितापूर्वसाधनत्वेन यवसाधारण्यम्। अपूर्वसाधनत्वं लक्षणया अवगम्यते, अतः यवसाधारण्यम् इति। तदप्रवृत्तौ कल्पितापूर्वसाधनत्वेन इति। तदप्रवृत्तौ व्रीहिशास्त्रस्य अप्रवृत्तौ कल्पितापूर्वसाधनत्वेन कल्पितम् अपूर्वसाधनत्वम् इत्युक्ते तत्र लक्षितपदेन लक्षितापूर्वसाधनत्वेन इत्युक्ते शब्दव्यापारः नास्ति इत्यभिप्रायः वा? शब्दव्यापारः नास्ति इत्यभिप्रायः वा? अपूर्वसाधनत्वम् इति अयं धर्मः लक्षितो वा न वा? व्रीहीन् प्रोक्षति, व्रीहीन् अवहन्ति इत्यादि विधिषु लक्षितः एव भवति अपूर्वसाधनत्वम् इति। परन्तु सः धर्मः, अपूर्वसाधनत्वम् इति धर्मः व्रीहिभिर्यजेत इति शास्त्रप्रमितः भवति विधिसत्त्वे। तादृशविध्यभावे कल्पितः इति। शास्त्र अन्यथानुपपत्ति कल्पितः, संस्कारविध्यन्यथानुपपत्ति कल्पितः इति अयं भेदः।
परन्तु तं भेदमादाय अत्र किम् उक्तं लक्षितापूर्वसाधनत्वेन यवसाधारण्यं तदप्रवृत्तो कल्पितापूर्वसाधनत्वेन इति तर्हि लक्षितपदं किं बोधयति इति स्वीकुर्मः शास्त्रेण लक्षितं शास्त्रेण बोधितम् इति एवम् अर्थं स्वीकृत्य एतस्याः पङ्क्तेः अर्थविवरणं कर्तुं शक्नुमः वा इति व्रीहिभिर्यजेत इति शास्त्रस्य सत्त्वे तु व्रीहिं प्रोक्षति इत्यत्र व्रीहिपदेन अपूर्वसाधनीभूत अर्थः लक्षितः तदप्रवृत्तौ व्रीहिभिर्यजेत इति शास्त्रस्य अप्रवृत्तौ तत्र व्रीहिं प्रोक्षति इत्यादौ साध्यत्वनिर्वाहार्थं कश्चन अर्थः कल्पितः सोऽपि लक्षित एव न कल्पने च इति इत्यतः उक्तम् इत्यतः कल्पितः तत्र तादृश उद्देश्यत्वं परन्तु एतैः किमुक्तम् अन्ते एतावतापि तन्निर्वाहः कथं स्यात् यदि कल्प्यमानपुरोडाशप्रकृतिभावलभ्यापूर्वसाधनत्वाकारेण व्रीहीणां प्रोक्षणादिसाध्यत्वम् इत्येतावत्पर्यन्तं न कल्प्येत इति तत्र शब्दतः व्रीहीनुद्दिश्यैव प्रोक्षणं विधीयते निर्वाहार्थं तेषां तु साध्यत्वम् अन्यथा अनुपपन्नम् इति कारणेन नाम स्वरूपेण अनुपपन्नम् इति कारणेन तेषां यत् साध्यत्वं शब्दतः उक्तं व्रीहीणां यत् साध्यत्वं शब्दतः उक्तं तत् न व्रीहित्वेन रूपेण किन्तु अपूर्वसाधनत्वाकारेण शर्पणविद्याक्षिप्त प्रकृत्युपादानापेक्षित प्रकृतिद्रव्यत्वेन तदानीमेव यवसाधारण्यम् अवगम्यते न एतावतापि तन्निर्वाहः कथं स्यादिति अग्रे इदानीं श्रपणविधिना प्रकृतिद्रव्योपादानं कृतं तत् संस्कृतानामेव व्रीहीणां भवति इति तु कल्प्यते तत् कल्प्यते इति सा एका कल्पना तदनन्तरं तेन आकारेण कल्पिता या अपूर्वसाधनता तेन आकारेण उद्देश्यता व्रीहीणाम् इत्यपि एका कल्पना इति उक्तं द्वितीया कल्पना नाम संस्कार विधौ श्रुतस्यैव व्रीहेः उद्देश्यत्वम् आध्यत्व निर्वाहाय अग्रे अपूर्वसाधनत्वपर्यन्त कल्पनम् अतः यत् व्रीहित्वं श्रुतं तत् त्यज्यते इति भावः एवमेव वस्तुतः एतादृशस्थले वयं किं कुर्मः सामान्यतः श्रुतम् अनुपपन्नम् इति कारणेन एवम् आक्षिप्तम् इति यद्भवति तदपि शक्यते चेत् शाब्दबोधे एव भासते इत्येव पर्यवसानं कुर्मः नो चेत् वयं किम् इत्थं वक्तुं न शक्नुमः वा सामान्यतः व्रीहिशास्त्रसत्त्वेपि व्रीहिभिर्यजेत इति शास्त्रमस्तु तस्मिन्नपि पक्षे व्रीहि न वहन्ति इत्यत्र व्रीहीणां स्वरूपेणैव अवहननसाध्यत्वम् इति उक्त्वा परन्तु स्वरूपेण अवहननसाध्यत्वं न सम्भवति यतः स्वयं सिद्धाः सन्ति व्रीहयः अतः तेषां वितुषीभावविशिष्टत्वेन रूपेण वदामश्चेत् अनर्थक्यं भवति तस्मात् व्रीहिभिर्यजेत इत्यनेन शास्त्रेण प्रमितं यदपूर्वसाधनत्वं तदाकारेण तेषाम् उद्देश्यत्वम् इति कल्पितं न तु शब्दतः लक्षितम् इति तत्र तस्मिन्नपि पक्षे वक्तुं शक्यते खलु एकस्मिन् पक्षे कल्पितम् अपूर्वसाधनत्वेन रूपेण उद्देश्यत्वं कल्पितम् अपरस्मिन् पक्षे अपूर्वसाधनत्वेन उद्देश्यत्वं लक्षितम् इति पक्षभेद एव न घटते इति किञ्चित् अत्र अस्वारस्यम् यदुक्तं व्रीहिभिर्यजेत इत्यनेन प्रमितमिति तेन किं प्रमीयते तद्विनैव अपूर्वसाधनत्वम् आगतं चेत् तेनापि एकम् अपूर्वीयत्वम् आपादनीयं न तेन किं प्रमीयते कथं प्रमीयते तेन न प्रमीयते वा तेन न ज्ञायते वा इदानीम् अपूर्वसाधनत्वपर्यन्तं तेन विनापि लक्षणं सम्भवति इति उक्तं तर्हि तेन किं कर्तव्यं तत् प्रवृत्तौ तु लक्षितमेव न तेन यागसाधनत्वं प्रमीयते यागसाधनत्वं तेन प्रमीयते इत्युक्ते कथं वक्तुं शक्यते प्रमाणं भवति अनुवादो भवति इति एवं विचारः आगतो वा
प्रमीयते इत्युक्ते तन्नावश्यकमिति अभिप्रायः। तदस्ति खलु, तद्वाक्यमस्ति चेत् तेन ज्ञायते इति अर्थः। तावदेव। प्रमीयते इत्युक्ते तेन ज्ञायमानं यदपूर्वसाधनत्वं। तन्न भवति चेदपि न भवति चेदपि अपूर्वसाधनपर्यन्तं लक्षणा आगता खलु तत्र व्रीहित्व। तदेव एतैः किमुक्तं, तद्वाक्यं न भवति चेत् व्रीहित्वस्य विवक्षा स्यादिति। व्रीहित्वस्य विवक्षा स्यादिति वक्तव्यं। तत्र कथम् इति इदानीं प्रक्रिया उच्यमाना अस्ति। व्रीहित्वस्य विवक्षा स्यादिति वक्तव्यं चेत् अपूर्वसाधनत्वेन रूपेण तेषाम् उद्देश्यत्वं वाक्येन लक्षणया बोधितं चेत् किं भवति, व्रीहित्वस्य अविवक्षा भवति। लक्ष्यतावच्छेदकगौरवपरिहाराय अथवा वृत्तिद्वय युगपद्वृत्तिद्वये विरोधः, लक्ष्यं शक्यम् इति अर्थद्वयं न स्वीकर्तव्यम् इति कृत्वा लक्ष्यस्थले यत्र लक्ष्यार्थः स्वीक्रियते तत्र शक्यार्थः परित्यज्यते इति कृत्वा अपूर्वसाधनत्वमेव लक्षितावच्छेदकम् इति अङ्गीकुर्मः। अत्र लक्षिता इति नास्ति एव। एवं रूपेण कदा स्वीकृतं, व्रीहिभिर्यजेत इति विधिसत्त्वपक्षे तेन ज्ञातम् अपूर्वसाधनत्वं, तदेव अपूर्वसाधनत्वम् अत्र लक्षणया उद्देशितावच्छेदकं भवति। तर्हि अवहननेन प्रोक्षणेन अपूर्वसाधनं भावयेत्, एवं रूपेण अर्थः वर्णयितुं शक्यते इति उक्तम्। नो चेत् तथा नोच्यते चेत् किं भवति, सम्यक् इदं वाक्यं पूर्वं व्रीहीन् उद्दिश्य प्रोक्षणादिकं विधत्ते, तर्हि स्वरूपेण व्रीहीणां सिद्धत्वात् साध्यत्वं न सम्भवति चेदपि तेन धर्मेण तेन संस्कारेण साध्यं यत् दृष्टं वा अदृष्टं वा तद्रूपेण साध्यत्वम् अङ्गीकुर्मः। तदानीं वाक्यार्थः किञ्चित् उपपन्नः भवति। सर्वथा स्वरूपेण साध्यत्वम् इति तु बाधितमस्ति। अतः व्रीहीन् अवहन्ति इति वाक्यं स्वीकुर्मश्चेत् अवहननेन वितुषान् व्रीहीन् भावयेत्, एवं रूपेण वाक्यार्थं सम्पादयामः। परन्तु इतः परम् आकाङ्क्षा भवति, किमर्थम् एवं विधानम् इति। एवं व्रीहीन् प्रोक्षति इत्यत्रापि अदृष्टसंस्कारं वा स्वीकुर्मः, दृष्टं वा स्वीकुर्मः, जलसंयोगरूपं दृष्टं वा स्वीकुर्मः, तादृशसंस्कारविशिष्टान् व्रीहीन् भावयेत् इति विनियोगं कृत्वा तेषाम् अत्र तु नियमस्थले एतादृशनियमस्य किं प्रयोजनम् इत्यपि एका जिज्ञासा भवति। अथवा एवं नियमस्य किं फलम् इति, तत्र प्रोक्षणविधानस्य किं फलम् इति एका जिज्ञासा अस्ति। तर्हि अग्रे एवं संस्कृतानां विनियोगं कल्पयामः। कल्पयित्वा एतेषां संस्कृतानाम् अपूर्वसाधनत्वं जानीमः। इतः परं किं कर्तव्यं, पूर्वं यः विनियोगः कृतः आसीत् सः व्रीहीणाम् एव व्रीहिषु प्रोक्षणस्य व्रीहिषु अवहननस्य कृतः यद्यपि, परन्तु पूर्वं ये व्रीहयः संस्कृताः संस्कारविधिना येषु संस्कारः बोधितः ते कीदृशाः अपूर्वसाधनत्वविशिष्टाः इति पश्चात् कल्प्यते। इत्युक्ते यतः शाब्दबोधे असमाप्ते तेषां यागसाधनत्वं न ज्ञायते। व्रीहीन् प्रोक्षति व्रीहीन् अवहन्ति इत्यादि वाक्यार्थबोधे असमाप्ते अजाते तेषां यागसाधनत्वं न ज्ञायते। संस्कारविध्यन्यथानुपपत्त्या खलु यागसाधनत्वं कल्पितम्। इत्युक्ते प्रकृतिद्रव्यत्वं प्रकृतिद्रव्यत्वेन रूपेण यागसाधनत्वम् इति साक्षात् विधानं तु नास्ति। इतः परम् अस्माभिः तदुद्देशेन व्रीह्युद्देशेन संस्कारो यः विहितः सः किमर्थः इति चेत् नो चेत् तेषां यागसाधनत्वं न स्यात् इति कृत्वा अपूर्वसाधनत्वेन रूपेण वा यागसाधनत्वेन रूपेण सा प्रमिता या उद्देश्यता पूर्वं व्रीहीणां सा अपूर्वसाधनत्वेन रूपेण इति पश्चात् निर्णीयते चेत्, पश्चात् एकः शाब्दबोधे जाते पुनः एकः शाब्दबोधः जायते वा न, सा उद्देश्यता अन्यथा स्वरूपेण न अनुपपद्यमाना एवं रूपेण भवति इति एकं ज्ञानं भवति। अन्यथा अनुपपत्या एकं ज्ञानं जायते इति स्थितिः। अयं कश्चन भेदः अस्ति। परन्तु उद्देश्यता स्तरद्वये कल्पना भवति वा? स्तरद्वये कल्पना, एवं स्तरद्वये कल्पना नाम पूर्वं प्रकृतिद्रव्यत्वेन अन्वयः
प्रकृतिद्रव्यत्वेन अन्वयः एकः कल्प्यते तस्मात् पूर्वं शाब्दबोधः भवति संस्कारविधिजन्यशाब्दबोधः संस्कारविधिजन्यशाब्दबोधवेलायां तु तत्तत् संस्कारविशिष्टत्वेन रूपेण उद्देश्यत दृष्टादृष्टसंस्कारविशिष्टत्वेन रूपेण उद्देश्यत एवं संस्कारविध्यन्यथानुपपत्या तेषां प्रकृतिद्रव्यत्वकल्पनया यागसाधनत्वे प्रमिते अपूर्वसाधनत्वेन रूपेण पूर्वं प्रमिता उद्देशिता अपूर्वसाधनत्वेन रूपेण इति पर्यवसानं भवति तर्हि एतावत् परन्तु व्रीहिभिर्यजेत इति विधिसत्त्वे तु यागसाधनत्वं ज्ञातं तर्हि अनेन रूपेण उद्देश्यतायां वैयर्थ्यशङ्कायां यागसाधनत्वं तु वाक्यान्तरेण ज्ञातं खलु अतः अपूर्वसाधनत्वं प्रमितं तेनैव आकारेण व्रीहिपदेन व्रीहीन् लक्षयित्वा अपूर्वसाधनत्वेन रूपेण उद्देश्यता इति वक्तुं शक्यते एवम् एवम् अभिप्रायः स्यात् एकत्र लक्षणः अन्यत्र लक्षितलक्षणः न लक्षितलक्षणः इति न एकस्य वाक्यस्य द्विवारं शाब्दबोधजनकत्वं न भवति खलु प्रथमतः लक्षितलक्षणः इति कथं प्रथमतः उभयत्रापि लक्षणा एव परन्तु एकत्र पार्यन्तिकलक्षणा एकत्र पार्यन्तिकलक्षणा न भवति पार्यन्तिकः अर्थः अन्यथानुपपत्या ज्ञायते लक्षणा इति उभयत्र कुतः इति उक्तं यतः दृष्टादृष्टसंस्कारविशिष्टत्वेन रूपेण व्रीहयः उद्देश्याः भवन्ति खलु तस्मात् मया तथा उक्तं यतः व्रीहिपदस्य तु व्रीहित्वावच्छिन्नमेव शक्यम् अथवा व्रीहित्वजातिः शक्या इति भवति वितुषीभावविशिष्टव्रीहिषु लक्षणा एव खलु स्वीकर्तव्या तस्मात् लक्षणा इति उक्तं तावदेव तर्हि इदानीम् अतः श्रुतस्य व्रीहेः परित्यागः नास्ति यवसाधारण्यं तु अस्ति श्रुतस्य व्रीहेः परित्यागः नास्ति इति वक्तुं न शक्यते यतः व्रीहीणां स्वरूपेण उद्देश्यता नास्ति किन्तु अपूर्वसाधनत्वेन रूपेण उद्देश्यता इति कथिते यवसाधारण्यं भविष्यति इति उच्यते अपूर्वसाधनत्वं तु यवेष्वपि अविशिष्टं तस्मात् यवसाधारण्यं भविष्यति तर्हि को विशेषः वाक्यसत्त्वे असत्त्वे इति पश्यामः तदेव इदानीम् उच्यते तत्र एतावतापि इति पङ्क्तेः तर्हि द्वितीयकल्पना आवश्यकी इत्यत्र तात्पर्यम् एवं एतावतापि तन्निर्वाहः नोच्यते हा तत्र सा कल्पना लक्षणा इति नोच्यते न लक्षणा इति नोच्यते यतः पूर्वं शाब्दबोधः जातः शाब्दबोधे सत्येव प्रथमकल्पना लब्धुं शक्यते तदनन्तरं या द्वितीयकल्पना सा तु कल्पनामात्रम् अन्यथानुपपत्तिप्रमाणेन लभ्यमाना कल्पना सा परन्तु कल्पना वा अस्ति खलु अपूर्वसाधनत्वेन रूपेण उद्देश्यता इति लाभः वाक्यगतपदेन लक्षणया वा भवतु कल्पने अन्यथानुपपत्या कल्पनया वा भवतु अपूर्वसाधनत्वेन उद्देश्यता इति तु अस्ति तस्मात् यवसाधारण्यं सिद्ध्यति व्रीहिशास्त्राभावेपि इति इदानीं शङ्का कृता तर्हि शब्दव्यापारानन्तरं विद्यमानापि कल्पना पश्चात् यवसङ्ग्राहिका भवति इति प्रसङ्गात् पृच्छामि आचार्याः अर्थवादस्थले प्रथमं यथाश्रुतः अर्थः लभ्यते ततः परं प्राशस्त्य बोधः प्राप्यते खलु तत्र द्विवारं बोधः भवति इति भाति नाम प्राशस्त्य लक्षणोपयुक प्राथमिकबोधः तत्र भवति खलु तत्र भवति तद्वत् अत्रापि भवतु इति शङ्कायाम् तत्र तस्य तत्र तात्पर्यं नास्ति प्राथमिकबोधजनने वाक्यस्य तात्पर्यं नास्ति अत्रापि समानं खलु अत्रापि प्राथमिकबोधे यः अर्थः प्राप्तः सः त्यज्यते खलु अग्रिमस्तरे अपूर्वसाधनत्व कल्पनया प्राथमिकबोधे प्राप्तः अर्थः त्यक्तः एव अत्रापि को विशेषः तर्हि अस्माभिः वाक्यस्य तत्र तात्पर्यं नास्ति इत्युक्ते
इमानि सोपानानि स्वीकृत्य वाक्ये तस्मिन् पदे अपूर्वसाधनत्वलक्षणा अस्मिन्नपि पक्षे सिद्ध्यति इति वक्तव्यं भवति। नाम यावत्पर्यन्तं पर्यवसित अर्थः न लभ्यते यावत्पर्यन्तम् अनर्थक्यपरिहारः न जायते एवं। तावत्पर्यन्तम् अस्माभिः गत्वा शब्दस्यैव तत्र तात्पर्यम् इति स्वीकृत्य प्रत्याय एव सः अर्थः स्वीकर्तव्यः इति अयं पक्षः सम्यगित्येव प्रतीयते, परन्तु ग्रन्थकारैः तथा नाश्रितम्। ग्रन्थकारैः एकस्मिन् पक्षे सः अर्थः शब्दतः लभ्यते, लक्षणया लभ्यते, अपरस्मिन् पक्षे अन्यथानुपपत्या लभ्यते इत्येव उक्तम्। उभयथापि यवसाधारण्यं लभ्यते एव इति चेत् न लभ्यते इति ब्रूमः। कथं? व्रीहिशास्त्रसद्भावे संस्कारवाक्यश्रुत तत्क्रियासाध्यत्वनिर्वाहाय व्रीहिपदानां व्रीहिशास्त्रसमर्पितापूर्वसाधनत्वलक्षणया प्रवृत्तौ अपूर्वसाधनत्वस्य अवहननानपेक्षस्रुवादिसाधारण्येन स्रुवादिव्यावर्तनाय तस्मिन् विशेषणीये व्रीहिगतत्वेन तद्विशेषणे व्रीह्यंशे शक्तिः अपूर्वसाधनत्वांशे लक्षणा इति वृत्तिद्वय विरोधप्रसङ्गात् तण्डुलप्रणालिकात्वेन तद्विशेषणीयम्। प्रणालिकात्वेन इत्यपेक्षया प्रणालिकत्वेन इति उच्यते चेत् तण्डुलः प्रणालिका यस्य साधनत्वस्य तण्डुलः प्रणाली भवति तत्साधनत्वं तण्डुलप्रणालिकम् इति। तण्डुलप्रणालिकात्वेन इति उच्यते चेत् अथवा तण्डुलप्रणालिकया इति उच्यते चेत् समीचीनं। प्रणालिकया विशेषणीयं साधनत्वम् इति वा उच्यते चेदपि समीचीनं। अतः तण्डुलप्रणालिकत्वेन इति भवति चेत् सम्यक् प्रतीयते। न लभ्यते व्रीहिशास्त्रसद्भावे एव यवसाधारण्यं लभ्यते, व्रीहिशास्त्राभावे यवसाधारण्यं न लभ्यते इति ब्रूमः इति उक्तं। कथं? व्रीहिशास्त्रसद्भावे संस्कारवाक्यश्रुततत्क्रियासाध्यत्वनिर्वाहाय व्रीहिशास्त्रमस्ति इति मन्यामहे, साध्यत्वनिर्वाहाय संस्कारवाक्यश्रुतं यत् तत्साध्यत्वं संस्कारसाध्यत्वं तत्क्रिया संस्कारजनिका या क्रिया तत्साध्यत्वनिर्वाहार्थं व्रीहिपदानां व्रीहिशास्त्रसमर्पितापूर्वसाधनत्वलक्षणया व्रीहिशास्त्रेण समर्पितं यद् अपूर्वसाधनत्वं तदधीनज्ञानं यत् अपूर्वसाधनत्वं तल्लक्षणया प्रवृत्तौ व्रीहिपदस्य इत्येव अलं खलु? बहूनि संस्कारवाक्यानि सन्ति खलु। संस्कारवाक्यानि बहूनि सन्ति खलु। व्रीहिन् प्रोक्षति, व्रीहिण अपहन्। अतः एकमेव पदं बहुधा आवर्तितम् इति कारणेन पदानेकत्वम्। अस्तु, अतः वयं मीमांसकाः शब्दनित्यत्ववादिनः भेदमपि नाङ्गीकुर्मः एकस्य पदस्य, तस्मात् कथं व्रीहिपदानाम् इति प्रत्युच्चारणं शब्दः भिद्यते। नैयायिकमते तु व्रीहिपदानाम् इति उपपन्नं भवति। अस्तु, तथैव कथञ्चित् उच्चारणभेदेन शब्देपि भेदं कल्पयित्वा व्रीहिपदानाम् इति प्रयुक्तम् इति मन्यामहे। व्रीहिपदानां व्रीहिशास्त्रसमर्पितापूर्वसाधनत्वलक्षणया प्रवृत्तौ अपूर्वसाधनत्वलक्षणया तानि पदानि प्रवर्तन्ते, नाम अर्थं बोधयन्ति, लाक्षणिकमर्थम् अपूर्वसाधनरूपमर्थं बोधयन्ति। तर्हि अपूर्वसाधनत्वस्य अवहननानपेक्षस्रुवादिसाधारण्येन इदम् अपूर्वसाधनत्वं नाम अपूर्वसाधनीभूतं भावयेदिति भवति खलु। अपूर्वसाधनीभूतत्वं कुत्र अस्ति इति चेत् अवहननापेक्षव्रीहियवादिषु वर्तते, अवहननानपेक्षस्रुवादौ अपि अपूर्वसाधनत्वमस्ति। अतः कथञ्चित् यागं निर्वर्त्य अपूर्वं साधयन्त्येव आज्यं वा स्रुवादिकं वा सर्वमपि।
अतः अवहननानपेक्षस्रुवादिसाधारण्येन स्रुवादिव्यावर्तनाय तस्मिन् विशेषणीये तस्मिन् अपूर्वसाधनत्वे विशेषणीये व्रीह्यादिगतमेव यदपूर्वसाधनत्वं नाम ये अवहननापेक्षाः सन्ति तत्रैव विद्यमानं यदपूर्वसाधनत्वं तदेव लक्षणीयम् अवहननानपेक्ष स्रुवादिनिष्ठम् अपूर्वसाधनत्वं न लक्षणीयम् इति चेत् अत्र तत्र च अपूर्वसाधनत्वं यथा भिन्नं प्रतीयेत तथा नाम स्रुवादिनिष्ठापूर्वसाधनत्वव्यावृत्तम् अपूर्वसाधनत्वं यथा व्रीह्यादिनिष्ठं प्रतीयेत तथा किञ्चित् विशेषणं दातव्यम् तर्हि केन विशेषणं दातव्यं केन विशेषणीयं तदपूर्वसाधनत्वम् इति चेत् व्रीहिगतत्वेन तद्विशेषणे एवं वक्तव्यं व्रीहिगतं यदपूर्वसाधनत्वम् इति तर्हि व्रीहिगतं यदपूर्वसाधनत्वं तद्विशिष्टं भावयेत् एवं रूपेण व्रीहिगतत्वेन तद्विशेषणम् अपूर्वसाधनत्वविशेषणं क्रियते चेत् व्रीह्यंशे शक्तिः इति एवं मन्यते चेत् दोषः यद्यपि विशिष्टे लक्षणा इति स्वीक्रियते चेत् व्रीहिगतापूर्वसाधनत्व व्रीहिपदेन व्रीहिः उपस्थापितः तत्सम्बन्धिनी लक्षणा शक्यसम्बन्धो लक्षणा इति उच्यते खलु तत्सम्बन्धी कः इति चेत् स्वनिष्ठापूर्वसाधनत्वम् इति तर्हि व्रीहिनिष्ठापूर्वसाधनं भावयेत् व्रीहिनिष्ठं यदपूर्वसाधन व्रीहिनिष्ठापूर्वसाधनत्वविशिष्टं भावयेत् इत्यर्थः भवति यदि व्रीहित्वं शक्यम् इति मन्यामहे तर्हि व्रीहित्वसमानाधिकरणापूर्वसाधनत्वविशिष्टं भावयेत् एवं रूपेण वक्तुं शक्यते परन्तु तत्र किं चिन्तितम् एवं सति इदमेव वक्तव्यं लक्षितावच्छेदकगौरवं व्रीहित्वस्यापि तत्र प्रवेशे लक्षितावच्छेदकगौरवम् इति एतैः किमुक्तं प्रायः लक्ष्यस्थले लक्ष्यार्थस्वीकारस्थले शक्यार्थस्य प्रवेशः क्रियते चेत् युगपद्वृत्ति सः शक्यार्थः केन रूपेण प्रतीतः नाम कया वृत्त्या प्रतीतः इति चेत् शक्त्या प्रतीतः तर्हि युगपद्वृत्तिद्वये विरोधः शक्त्या लक्षणया च शब्दः अर्थं बोधयति इति स्यात् एवं तु न भवेत् युगपद्वृत्तिद्वयं न स्वीकर्तव्यम् इत्यतः अत्र व्रीह्यं यदि वयम् एवं लक्षयामः अर्थं व्रीहिगतापूर्वसाधनत्वविशिष्टं भावयेत् इति तर्हि व्रीहिपदार्थः शक्त्या उपस्थितः अपूर्वसाधनत्वविशिष्टः लक्षणया उपस्थितः इति कृत्वा युगपद्वृत्तिद्वये विरोधः भवति लक्षितावच्छेदकगौरवभ्यः यदि व्यापारेण व्यावृत्ति सम्पाद्यते व्यापारस्तु महान् अस्ति ततोपि महत्तरः अस्ति अथ च अयं च व्यापारः अश्रुतः अपि अस्ति खलु एवं तर्हि किं साधीयान् अस्ति अयं विचारः कौस्तुभे आगतः यद्यपि श्रुतं शक्यतावच्छेदकमेव लघुभूतमस्ति खलु तत्परित्यज्य दीर्घा प्रणाली कुतः लक्ष्यते इति तत् किञ्चित् दृष्ट्वा वक्तव्यम् अयं विचारः आगतः अपूर्वसाधनत्वलक्षणायां श्रुतं व्रीहित्वं परित्यज्य किमर्थं तण्डुलादिप्रणाळी विशेषणत्वेन आश्रीयते इति किमर्थम् इति चेत् यवसाधारण्यार्थं पश्यामः अत्र प्रमाणं किं युक्तिः का परन्तु इदं सर्वैः शास्त्रकारैः अङ्गीकृतमस्ति प्रणाली निवेश्यते इति आवत्तः हविर्धारणद्वारा यदपूर्वसाधनं तत् पर्णतया भावयेत्
पर्णमयीजुहुर्भवति इत्यत्रापि एवमेव वाक्यार्थः न्यायप्रकाशादारभ्य अस्माभिः पठितः अस्ति। तर्हि येन रूपेण तद्द्रव्यं यद्द्रव्योद्देशेन कश्चन संस्कारः अथवा किञ्चित् विधीयते तस्य द्रव्यस्य उद्देश्यता तद्द्रव्यं येन रूपेण अपूर्वं साधयति। अवदानं कृत्वा जुह्वां हविः धार्यते, एवम् अवत्तस्य हविषः धारणं सम्पाद्य जुहुः यागं निर्वर्त्य अपूर्वं साधयति इति कृत्वा तत्र अवत्तहविर्धारणं द्वारत्वेन स्थापितम्। एवमेव तत्र व्रीहयः कथं यागसाधनीभूताः तण्डुलादिद्वारा इति कृत्वा तत्र तण्डुलादिकं द्वारत्वेन प्रविशति, प्रणाल्यां प्रविशति। अतः अपूर्वसाधनत्वांशे लक्षणा व्रीह्यंशे शक्तिः इति मास्तु वृत्तिद्वयविरोधः भवति। तस्मात् तण्डुलप्रणालिकत्वेन तद्विशेषणीयम् अपूर्वसाधनत्वं विशेषणीयं। नाम तण्डुलश्रपणादिद्वारा यदपूर्वसाधनं तद्भावयेत् इति। तण्डुलप्रणाड्या अपूर्वसाधनत्वञ्च यवानुगतम् इति तद्रूपोद्देशेन विधीयमानानां संस्काराणां यवसाधारण्यं लभ्यते। तण्डुलप्रणाड्या अपूर्वसाधनं भावयेत् इत्युक्ते यवानामपि तादृशं तण्डुलप्रणाड्या अपूर्वसाधनत्वमस्ति, तत्साधारण्यं सिद्ध्यति कस्य प्रोक्षणादेः। इदं कस्मिन् पक्षे व्रीहिभिर्यजेत इति शास्त्रसत्त्वपक्षे। व्रीहिशास्त्राभावे तु व्रीहीणाम् अपूर्वसाधनत्वस्य प्राग् अनुपस्थितत्वेन तत्तत्क्रियासाध्यत्वानुपयोगिनापि व्रीहित्वेनैव उपरक्तेषु व्रीहिषु भाविविनियोगमूलक तत्तत्क्रियासाध्यत्वोपयोगि रूपसंभावनया संस्कारवाक्येषु प्रवृत्तेषु तन्निर्वाहार्थं पुरोडाशप्रकृतिद्रव्यत्वकल्पनया यद्व्रीहीणाम् अपूर्वसाधनत्वम् अवगम्यते तत्स्रुवादिषु अतिप्रसङ्गवारणाय उपस्थितेन व्रीहिगतत्वेनैव विशेषयितुं शक्यम्। शब्दसमर्पणीये इव कल्पनीये तस्मिन् वृत्तिद्वयविरोधाभावात्। यदा तु व्रीहीन् अवहन्ति अथवा व्रीहीन् प्रोक्षति इत्यादि शास्त्रेषु कल्पनया अपूर्वसाधनत्वावच्छिन्नस्य उद्देश्यता प्राप्यते, तदानीं व्रीहित्वं विवक्षितमेव भवति इति उच्यते। कुतः विवक्षितमेव भवति इत्युक्ते कल्पनायाम् अपूर्वसाधनत्वेन रूपेण उद्देश्यता इति यदा वदामः तदानीं तद् अपूर्वसाधनत्वम् अतिप्रसक्तं, तत्रापि अयं दोषः अस्ति खलु। अपूर्वसाधनत्वेन रूपेण उद्देश्यता इति चेत् अपूर्वसाधनत्वं श्रुवादिष्वपि अस्ति, तत्रापि अवघातः स्यादिति। अतः अवघातापेक्षेष्वेव यथा अवघातस्य नियमः स्यात् तथा वक्तव्यम् इति चेत् किं कर्तव्यं? तद् अपूर्वसाधनत्वं केनचित् विशेषणेन विशेषणीयं। केन विशेष्येत इत्युक्ते व्रीहिगतत्वेन रूपेण। यतः इदानीं तु अपूर्वसाधनत्वेन उद्देश्यता इति कल्प्यते, न तु शब्देन अपूर्वसाधनत्वेन उद्देश्यता इति बोधयति। शब्दः एतदेव बोधयति, प्रोक्षणेन अदृष्टसंस्कारविशिष्टान् व्रीहीन् भावयेत् इत्येव बोधितं श्रुतशब्देन। अनन्तरम् एतादृशसंस्कारविध्यन्यथानुपपत्त्या यः विनियोगः ज्ञातः तादृशविनियोगबलात् यत् अपूर्वसाधनत्वं ज्ञातं तेन आकारेण एतस्य वैयर्थ्यपरिहाराय तेन आकारेण उद्देश्यता स्वीकृता। तदानीं च अतिप्रसङ्गनिराकरणार्थं यद्विशेषणं प्रवेश्यते तत् श्रुतत्वात् व्रीहिगतत्वमेव भवतु। व्रीहिगतत्वमेव अपूर्वसाधनत्वे विशेषणम्। अतः श्रुतं परित्यज्य किमर्थं श्रुतं व्रीहित्वं वा व्रीहिं वा परित्यज्य किमर्थम् अश्रुततण्डुलादिप्रणाली स्वीकर्तव्या इति उपस्थितत्वात् व्रीहिगतत्वमेव विशेषणं भविष्यति। इदानीं युगपद्वृत्तिद्वयविरोधः इति दोषः नास्ति। कुतः?
शब्दतः यदा उद्देश्यम् एवं बोधितं भवति नाम अपूर्वसाधनरूपम् उद्देश्यं बोधितं भवति तदानीं व्रीहीणां विवक्षा कर्तुं न शक्यते वृत्तिद्वयविरोधात् शक्त्या व्रीहयः उपस्थिताः भवन्ति इति कल्पनायां तु वृत्तिद्वयविरोधः इति नास्ति केनचित् विशेषणेन विशेषणीयम् अपूर्वसाधनत्वं तत्तु श्रुतं व्रीहित्वमपि भवितुमर्हति व्रीहिकतत्वमपि भवितुमर्हति व्रीहिशास्त्राभावे तु व्रीहीणाम् अपूर्वसाधनत्वस्य प्रागनुपस्थितत्वेन तस्यामवस्थायां केवलं व्रीहीनुद्दिश्यैव प्रोक्षणादिकं विधातव्यं भवति तत्तत्क्रियासाध्यत्वानुपयोगिनापि व्रीहित्वेनैव उपरक्तेषु व्रीहिषु भाविविनियोगमूलक तत्तत्क्रियासाध्यत्वोपयोगि रूपसंभावनया संस्कारवाक्येषु प्रवृत्तिषु इदानीं संस्कारवाक्यानि कथं प्रवृत्तानि व्रीहित्वो यद्यपि क्रियासाध्यत्वरूपे अनुपयुक्तानि व्रीहित्वादीनि परन्तु क्रियासाध्यत्वानुपयोगि व्रीहित्वादिना एव उपरक्तेषु व्रीहिषु भावि एवं संस्कारविधाने यः भावी उपयोगः व्रीहीणां स्यात् तेन विनियोगेन क्रियासाध्यत्वरूपं लभ्येत इति संभावनया संस्कारविधेः प्रवृत्ताः साध्यत्वानुपयोगिरूपोपरक्त उद्देश्येष्वेव संस्कारविधेयः प्रवृत्ताः तन्निर्वाहार्थं संस्कारवाक्येषु प्रवृत्तेषु तन्निर्वाहार्थं संस्काराणां निर्वाहार्थम् इति वक्तव्यम् अथवा तादृशविनियोगस्य निर्वाहार्थम् इति वा पुरोडाशप्रकृतिद्रव्यत्वकल्पनया यत् व्रीहीणाम् अपूर्वसाधनत्वम् अवगम्यते संस्कारविधीनाम् अन्यथा अनुपपत्तिः स्यात् यदि तेषाम् उपयोगः नास्ति तस्मात् पुरोडाशप्रकृतिद्रव्यत्वं कल्प्यते अनेन च रूपेण यत् व्रीहीणाम् अपूर्वसाधनत्वम् अवगम्यते तत् श्रुवादिषु अतिप्रसङ्गवारणाय व्रीहिकतत्वेनैव विशेषयितुं शक्यम् इति कुतः उपस्थितत्वात् शब्दसमर्पणीये इव कल्पनीये तस्मिन् वृत्तिद्वयविरोधाभावात् तद्विशेषितञ्च श्रुवादिभ्य इव यवेभ्योऽपि व्यावृत्तं तद्विशेषितं व्रीहिकतत्वेन विशेषितं यदपूर्वसाधनत्वं तच्च यथा श्रुवादिषु नास्ति तथा यवेष्वपि नास्ति व्रीहिगतमम् अपूर्वसाधनत्वम् अतः संस्काराणां यवसाधारण्यं न लभ्यते तत्र व्रीहिगत अपूर्वसाधनत्व लक्षण न शक्यते वा यतः वृत्तिद्वयविरोधः किमर्थम् उच्यते तत्र न वस्तुतः वृत्तिद्वयविरोधः नास्ति इति इदानीं चिन्तितं खलु गङ्गायां घोषः इत्यत्रापि तर्हि वृत्तिद्वयविरोधः इति स्यात् इति विचारः आगतः अयं दोषः न तिष्ठेत् एवमेव अतः तदेव मया उक्तम् अत एव लक्षितावच्छेदकगौरवम् इति मया उक्तं परन्तु भवता तदुपरि पृष्टं लक्षितावच्छेदकगौरवम् इत्युक्ते ततोपि अधिकं गौरवमस्ति खलु प्रणालीप्रवेशे इति तदानीमेव मया उक्तं तर्हि द्रष्टव्यम् इति तथा वैकृतेषु नैवारादिषु तेषाम् अतिदेशेन प्राप्तिरपि न लभ्यते वैकृते यदि व्रीहित्वेन रूपेण व्रीहीन् उद्दिश्य अपूर्वसाधनत्वम् अस्तु नाम व्रीहिगतत्वेन रूपेण अपूर्वसाधनत्वं विशेष्य तादृशापूर्वसाधनत्वेन रूपेण उद्देश्यतां स्वीकुर्मश्चेत् विकृतिषु यदा व्रीहयः अपूर्वसाधनीभूताः भवन्ति तदा एव तेषु प्रोक्षणं लब्धुं शक्यते केवलम् अपूर्वसाधनीभूतद्रव्योद्देशेन प्रोक्षणं चेत् विकृतिषु निवाराः द्रव्यत्वेन वर्तन्ते चेत् तत्रापि प्रोक्षणं स्यात् इदानीं व्रीहिरूपं यत् अपूर्वसाधनं तत्रैव प्रोक्षणम् इति चेत् विकृतौ अतिदेशेन प्रोक्षणलाभेपि व्रीहिष्वेव लाभः स्यात् नीवारेषु न इति तथा वैकृतेषु नीवारादिषु तेषाम् अतिदेशेन प्राप्तिरपि न लभ्यते व्रीहिरूपद्वाराभावात् अतः व्रीहिशास्त्रम् अन्यलभ्यनियमद्वारा इत्युक्ते संस्कारविधिभिः लभ्यः यः नियमः तद्वारा यवेषु प्रोक्षणादिप्राप्त्यर्थं
अवहननादिनियमार्थञ्च पर्यवस्यति इति समनन्तरप्रदर्शनीययोः द्वयोरपि तदुदाहरणम् इति युक्तमेव। इदानीं नन् वस्त्वेवं कपालेषु श्रपयति इति विधिः एव उदाहरणम्। अत्र यदुक्तं तदयुक्तं नियमार्थं व्रीहिशास्त्रम् इति तदयुक्तम् इति। तर्हि इदानीं किम् आयातं पूर्वं तु तस्य व्रीहिशास्त्रस्य नियमार्थत्वम् इति उक्तं, प्रकृत्युपादाननियमार्थत्वम् इति। ननु इत्यारभ्य प्रकृत्युपादाननियमः अन्यतः लभ्यते, संस्कारविधिः विधिभिः लभ्यते। एतस्य व्रीहिशास्त्रस्य यवेषु प्रोक्षणादिप्राप्त्यर्थत्वम् इति इदानीम् उक्तम्। एवं नीवारेष्वपि प्रोक्षणादिप्राप्त्यर्थत्वं व्रीहिशास्त्रस्य अन्यलभ्यनियमद्वारा यवेषु प्रोक्षणादिप्राप्त्यर्थम् अवहननादिनियमार्थञ्च पर्यवस्यति इति समनन्तरप्रदर्शनीययोः द्वयोरपि तदुदाहरणम् इति युक्तमेव इति उक्तम्। मध्ये नैतदपि युक्तम्, इदमपि फलम् अन्यतः एव लभ्यते इति शङ्कां कृत्वा, यतः सः नियमः प्रकृतिद्रव्यनियमः तेनैव लब्धव्यः इति नास्ति। प्रकृतिद्रव्यनियमः अन्येन सिद्ध्यति, अपूर्वसाधनत्वलक्षणापि तत एव सिद्ध्यति, तेन यवसाधारण्यमपि लभ्यते इति सर्वमपि एतद्विध्यभावेपि सिद्ध्यति इति मध्ये शङ्कां कृत्वा न एतद्विध्यभावे न सम्भवति इति एतेषां पक्षः उपन्यस्तः। यतः प्रथमं यः शाब्दबोधः जायते तत्र अपूर्वसाधनत्वेन तु विवक्षा नास्ति, तत्र तु व्रीहिगतत्वेन रूपेण विशेषणं दातव्यं भवति। यदि अयं विधिः न स्यात् तर्हि भेदः अस्ति इति कृत्वा अस्य विधेः इदं प्रयोजनं यवसाधारण्यसिद्धिः प्रयोजनं भवति इति उक्तम्। इदं सर्वं कुतः आरभ्य उक्तं? नन्वस्त्वेवं कपालेषु श्रपयति इति विधिरेव उदाहरणम्। अत्र यदुक्तं तदाक्षिप्तप्रकृत्युपादानापेक्षितव्रीहिनियमार्थं व्रीहिशास्त्रम् इति तदयुक्तम् इति आरब्धम्। इदानीं तत् समर्थनीयं खलु, तदाक्षिप्त कपालेषु श्रपयति इति परिसङ्ख्यात्मकम् उपपद्यते एव। यतोहि कपालेषु श्रपयति इति विधिसत्त्वे अर्थलोपात् चित्रेष्टौ तस्य न। इदानीं किं भवति, कपालेषु श्रपयति इति विधिना श्रपणं विहितं, श्रपणविधिना उपादानम् आक्षिप्तम् तादृशप्रकृतिद्रव्यसमर्पकं शास्त्रं किम् इति चेत् इदं नास्ति, इदं व्रीहिभिर्यजेत इति मास्तु, व्रीहि न वहन्ति इत्यादिकं भवति इति तयोः च अतिदिश्यन्ते, तयोः च अतिदिश्यन्ते। एवं व्रीहिरेव अतिदिश्यते इत्युक्ते संस्काराः अतिदिश्यन्ते, संस्काराः अतिदिश्यन्ते। व्रीहिनियमोऽपि सिद्ध्यति कदा? श्रपणसत्त्वे इति इदं प्रयोजनं तत एव सिद्ध्यति। अतः व्रीहिभिर्यजेत इति किमर्थम् इत्युक्ते तस्यापि सार्थक्यम् एवं व्यवसाधारण्यसिद्ध्यर्थत्वेन इति एवम् उक्तं, सम्यक्। परन्तु नन्वस्त्वेवम् इति उक्त्वा इति तदयुक्तम् इति यदुक्तम्, एवं चेत् अयं कश्चन पूर्वपक्षः प्रचलति इति प्रतीतिः भवति खलु। नियमार्थम् इदं यदागतम् इति उच्यते तन्नास्ति इति इदं शास्त्रम् इत्यत्र व्रीहिभिर्यजेत इति शास्त्रं किमर्थं? व्रीहिनियमार्थं तन्नास्ति इति उच्यते। तदेव तन्नास्ति इति वस्तुतः एतत् कपालेषु श्रपयति इति
अत्र उदाहरणं भवति इत्युक्ते अन्यलभ्यप्राप्तिपूर्वकपरिसङ्ख्यायाम् उदाहरणं भवति चेदपि व्रीहिशास्त्रं तु केवलनियमार्थं न भवति, किन्तु अन्यलभ्य नियमपूर्वक प्राप्त्यर्थं नियमार्थं च इति एवं वस्तुतः इति किमपि आरब्धव्यं खलु। प्रसङ्गादेव परन्तु नन् वस्तु एवम् इति आरब्धं चेत् स्वाभिप्रेतं नास्तीव आरब्धं, परन्तु एतस्य खण्डनं न कृतं खलु। अस्तु पश्यामः। अपि च अस्ति व्रीहिशास्त्रस्य अन्यदपि प्रयोजनम्। अश्वशफ अन्यदपि इदं तु प्रयोजनं नास्ति, तावता व्रीहिशास्त्रं व्यर्थम् इति किं नियमस्तु प्रयोजनं नास्ति। व्रीहिभिर्यजेत इत्येतद्विध्यभावेपि संस्कारविधिभिरेव नियमः सिद्ध्यति, नियमस्तु प्रयोजनं नास्ति। तर्हि किं प्रयोजनम् इति यवसाधारण्यम् एकं प्रयोजनम् इति उक्तं। विकृतिष्वपि यवादिसाधारण्यं, प्रकृतौ यवसाधारण्यं, विकृतिषु अतिदेशः, निवारादिषु अतिदेशः इति एतत् प्रयोजनमिति उक्तम्। इतोपि अन्यदपि प्रयोजनम् अस्ति इति उच्यते। अश्वशफपरिमाणाय शेषकार्येभ्यश्च अपर्याप्तानां पुरोडाशजातिमात्रसम्पादनसमर्थानाम् अल्पानां व्रीहीणां लाभे तत्पर्याप्तानपि व्रीहिप्रतिनिधीन् निवारान् अपहाय मुख्यानां व्रीहीणाम् उपादानम् इति इदं प्रयोजनम्। व्रीहयः विहिताः मुख्यतया, निवारास्तु व्रीहयः न लभ्यन्ते चेत् प्रतिनिधित्वेन भवेयुः। व्रीहयः अल्पाः एव लब्धाः। तत्र अश्वशफपरिमाणं पुरोडाशस्य परिमाणं कियत् भवेत् इत्युक्ते अश्वशफतुल्यं भवेत् इति अस्ति। पुरोडाशत्वजातिः भवेत्, नाम पुरोडाशः इति किञ्चित् अत्यन्तम् एतावत् क्रियते चेत् पुरोडाशः इति वक्तुं न शक्यते खलु। किम् उच्यते, किञ्चित् आमलकपरिमाणं वा भवेत्, अथवा एवं पिण्डम् इत्युक्ते कुक्कुटाण्डपरिमाणम् इति वदामः, तादृशपरिमाणं वा भवेत्। ततोपि अल्पपरिमाणं भवति चेत्, द्राक्षादिपरिमाणं भवति चेत् तत् पुरोडाशत्वजात्यभिव्यक्तिरेव तत्र न भवति। अतः किमुक्तं, पुरोडाशजातिमात्रसम्पादनसमर्थानाम् अल्पानां व्रीहीणां लाभे तावन्तः व्रीहयः लब्धाः, परन्तु अश्वशफपरिमाणं न भवति। अग्रे शेषकार्याणि कर्तव्यानि। शेषकार्याणि इत्युक्ते स्विष्टकृतीडा, चतुर्धाकरणभक्षणादिकम् अस्ति, एतत् सर्वं कर्तुं न शक्यते। एवं व्रीहयः लब्धाश्चेत् किं कर्तव्यं? निवारास्तु अधिकाः सन्ति, पर्याप्ताः सन्ति। तर्हि व्रीहयः ग्राह्याः उत निवाराः इत्युक्ते तत्पर्याप्तानपि व्रीहिप्रतिनिधीन् निवारान् अपहाय सर्वकार्यपर्याप्ताः व्रीहिप्रतिनिधयः निवाराः, तथापि तान् त्यक्त्वा मुख्यानां व्रीहीणाम् उपादानं कर्तव्यम् इति अयं व्रीहीणां तस्यां परिस्थितौ अपि व्रीहीणामेव उपादानं कर्तव्यम् इति अयं नियमः व्रीहिभिर्यजेत इति विध्यधीनः भवति इति। कथम्? तदभावे हि पुरोडाशश्रपणव्रीहिसंस्कारविधिसामर्थ्यात् पुरोडाशप्रकृतित्वेन कल्प्यमानाः व्रीहयः पुरोडाशाङ्गत्वमेव प्रतिपद्येरन् न यागाङ्गत्वम्। व्रीहिभिर्यजेत इति विध्यभावे व्रीहीणां पुरोडाशाङ्गत्वं स्यात्, यागाङ्गत्वं न स्यात्। यतः पुरोडाशश्रपणं कर्तव्यम्, अतः उपादानद्रव्यं ग्राह्यं, व्रीहीणां च संस्काराः विहिताः, ते च कैमर्थ्याकाङ्क्षायां प्रकृतिद्रव्यत्वेन अन्वीयन्ते इति कृत्वा तेषां पुरोडाशाङ्गत्वं स्यात्, यागाङ्गत्वं न स्यात्। ततश्च अश्वशफपरिमाणस्विष्टकृदिडा प्राशित्रचतुर्धाकरणभक्षणादीनां व्रीहीणाञ्च पुरोडाशाङ्गत्वाविशेषेण तावत्पर्याप्तव्रीह्यलाभे बहूनां तेषामङ्गानां बाधात् वरमेकस्य व्रीहिरूपाङ्गस्य बाधयति निवारोपादानं प्रसज्येत। इदानीं पुरोडाशस्य कानि अङ्गानि भवन्ति? अश्वशफपरिमाणं स्विष्टकृत्, यतः स्विष्टकृत् शेषकार्यं खलु, अतः पुरोडाशस्य अङ्गं भवति। इडा प्राशित्र चतुर्धाकरणभक्षणानि,
इमानि यानि भक्षणानि तेषाम् एवं व्रीहीणाञ्च पुरोडाशाङ्गत्वम् इति एतेषां सर्वेषां पुरोडाशाङ्गत्व अविशेषेण व्रीहिरूपमङ्गं स्वीक्रियते चेत् एतत् सर्वं बाध्यते अश्वशफपरिमाणं स्विष्टकृत् इडाप्राशित्रचतुर्धाकरणभक्षणानि इति इमानि अङ्गानि बाध्यन्ते अतः तावत्पर्याप्तव्रीह्यलाभे बहूनां तेषाम् अङ्गानां पुरोडाशाङ्गानां बाधात् वरम् एकस्य व्रीहिरूपस्याङ्गस्य बाधः इति नीवारोपादानं प्रसज्येत व्रीहिशास्त्रसद्भावे तु तेन व्रीहीणां यागाङ्गत्वे बोधिते पुरोडाशावृद्धे यागे हविष्ट्वेन साक्षात् यागसाधनत्वम् अलभमानानां तेषाम् अरुणाधिकरणन्यायेन श्रपणविद्याक्षिप्तप्रकृत्युपादानापेक्षितप्रकृतिद्रव्यतया पार्ष्णिकान्वयकल्पनेऽपि यागाङ्गत्वमेव अवतिष्ठते न तु पुरोडाशाङ्गत्वम् यथा मिश्रणं न शक्यते वा नाम व्रीहिस्वीकारं कृत्वा मिश्रणं न भवति न भवति मिश्रणं कुतो न भवति इति न सोऽपि अपर्याप्तः अंशः निवारेण पूर्यतां नाम मुख्यः व्रीहिः अपि अस्ति अनुग्रहः जातः तथा न भवति तत्रापि सोऽपि विचारः आगतः इति भाति यवव्रीहि विषये मिश्रणविषये विचारः श्रुतः यवव्रीहि मिश्रणम् इति त्यज्यताम् कदाचित् एकस्मिन् प्रयोगे यवः एकस्मिन् प्रयोगे व्रीहि इत्यपि न भवति इति भाति यवैः प्रयोगः आरब्धश्चेत् यवैरेव आजीवनं कर्तव्यः प्रयोगः एवं तत्र नीवाराणां व्रीहीणाञ्च व्रीहीणाम् अलाभे नीवाराणां मिश्रणं कुतो न इति यावता अंशेन मुख्यद्रव्यस्य अलाभः एवमेवं तावता एव निवाराणां प्रतिनिधित्वेन प्राप्तिः यदि अंशतः विनियोगः कृतः स्यात् तर्हि अंशतः प्रतिनिधिः स्वीकर्तुं शक्यते समग्रस्य विनियोगः कृतः खलु समग्रस्य नाम पुरोडाशः यथा निर्मीयते एवम् उक्तानि अङ्गानि यथा उपपद्यन्ते तथा व्रीह्युपादानं विवक्षितं तन्न सम्भवति चेत् मुख्यत्याग एव निवाराहमात् एव स्वीकर्तव्यः इति मिश्रणं नोपपद्यते विनियोग न इदानीं सुतरां न सन्ति चेत् निवारा एव ग्राह्यः चिन्ता नास्ति व्रीहयः किञ्चित् सन्ति खलु तैः सह निवाराः कुतो न स्वीकर्तुं शक्यन्ते बहूनां पौरोडाधिकानामपि अबाधनं स्यात् अन्येषां स्वीकारे विरोधः नास्ति व्रीहि परित्यागे किं प्रमाणम् इति प्रश्नः विद्यमानानामपि व्रीहीणां मुख्यद्रव्याणां कुतः परित्यागः इति प्रश्नः अस्ति चिन्तयामः तर्हि अरुणया पिङ्गाक्ष्या एकः अन्या सोमं क्रीणाति इत्यत्र प्रथमतः क्रये अन्वयः भवति आरुण्यस्य तस्य साक्षात् क्रयसाधनत्वं न सम्भवति इति कृत्वा द्रव्यपरिच्छेदकत्वेन क्रयसाधनत्वम् इति पश्चात् अस्माभिः पार्ष्ठिकबोधे अवगम्यते चेदपि आरुण्यस्य किं प्रति अङ्गत्वम् इति पृष्टे शब्दतः किं प्रति अङ्गत्वं प्रमितं क्रयं प्रति अतः क्रयाङ्गत्वम् इत्येव वयं वदामः यद्यपि तस्य साक्षात् क्रयसाधनत्वं नास्ति द्रव्यपरिच्छेदद्वारा एव इति तत्पश्चात् अवगम्यते तथैव व्रीहिभिर्यजेत इति साक्षात् यागसाधनत्वम् अवगतं तच्च यागसाधनत्वं पुरोडाशेन अवरुद्धे यागे साक्षात् न सम्भवति इति कृत्वा पुरोडाशप्रकृतिद्रव्यत्वेन इति पश्चात् ज्ञायते चेदपि आदौ अवगतं यागाङ्गत्वं भवत्येव अतः व्रीहिभिर्यजेत इति वाक्यसत्त्वे तु व्रीहीणां किं प्रति अङ्गत्वं यागं प्रति अङ्गत्वं तद्वाक्याभावे तु श्रपणविधिना प्रकृतिद्रव्योपादानम् आक्षिप्यते चेत् व्रीहीणां किं प्रति अङ्गत्वं पुरोडाशाङ्गत्वम् एवं रूपेण भेदः अस्ति
व्रीहिशास्त्रसद्भावे तु तेन व्रीहीणां यागाङ्गत्वे बोधिते पुरोडाशावरुद्धे यागे हविष्ट्वेन साक्षात् यागसाधनत्वम् अलभमानानां तेषाम् अरुणाधिकरणन्यायेन श्रपणविद्याक्षिप्त प्रकृत्युपादानापेक्षित प्रकृतिद्रव्यतया पार्ष्णिकान्वयकल्पनेऽपि यागाङ्गत्वमेव अवतिष्ठते न तु पुरोडाशाङ्गत्वम्। कुतः श्रुतयागाङ्गत्वनिर्वाहायैव पार्ष्णिकान्वयकल्पनात्। अतएव आरुण्यस्य पार्ष्णिकान्वयकल्पनेऽपि क्रये एव अङ्गत्वं न तु द्रव्ये इति प्रतिपादितम् अरुणाधिकरणे। अरुणाधिकरणेऽपि द्रव्यं प्रति अङ्गत्वं न क्रयं प्रत्येव अङ्गत्वम् इति प्रतिपादितम्। ततश्च बहुभ्यः यागाङ्गभूतेभ्यः अश्वशफपरिमाणशेषकार्येभ्यः व्रीहीणां प्रधानाङ्गतया अत्र बहुभ्यः अंगभूतेभ्यः अश्वशफपरिमाण शेषकार्येभ्यः व्रीहीणां प्रधानाङ्गतया वस्तुतः बहुभ्यः अंगाङ्गभूतेभ्यः इति स्यात्। यागाङ्गाङ्गभूतेभ्यः इति वा अथवा यागपदमेव मास्तु अंगाङ्गभूतेभ्यः इति वा भवेत्। अत्र पाठान्तरं दत्तम्। अतश्च बहुभ्यः अंगभूतेभ्यः इति। मम तु प्रतीयते बहुभ्यः अंगाङ्गभूतेभ्यः इति पाठः स्यात्। अनन्तरं लेखकेन अंगाङ्गभूतेभ्यः इति लेखनं कदाचित् पुनरुक्तम् इति मत्वा एकम् अङ्गपदं परित्यक्तम् इति स्यादिति भाति। कथम् एवं पाठभेदाः आगताः इत्युक्ते एवं लेखकबुद्धिवशात् भवितुम् अर्हति। किञ्चित् तत्र पूर्व पार्ष्णिकान्वयः इति वा पार्ष्ठिकान्वयः उभयं भवति। उभयथा प्रयोगाः सन्ति। यतः पृष्ठे भवः पार्ष्ठिकः, पृष्णौ भवः पार्ष्णिकः। पृष्णिः इत्युक्तेपि अयं भागः उच्यते। पार्ष्णिः इत्येव वा? पार्ष्णौ भवः इति पृष्णिः इति न। अतः उभयथापि पाठाः भवन्ति पार्ष्णिकान्वयकल्पनेऽपि इति। अस्तु, अत्र अङ्गाङ्गभूतेभ्यः इति पठितं चेत् सम्यक् प्रतीयते। पश्यामः। तर्हि बहुभ्यः अङ्गाङ्गभूतेभ्यः अङ्गं नाम पुरोडाशः, तस्य अङ्गभूतं किमस्ति? अश्वशफपरिमाणं शेषकार्याणि च। तदपेक्षया व्रीहीणां प्रधानाङ्गतया अङ्गगुणविरोधाधिकरणन्यायेन, अङ्गगुणविरोधे च तादर्थ्यात् इति न्यायेन, ये इष्ट्या पशुना सोमेन वा यजेत इत्यत्र इष्टिः पशुयागः सोमयागः एतत् सर्वमपि कस्मिन् काले कर्तव्यं? पौर्णमास्याम् अमावास्यायां वा कर्तव्यम्, अमावास्यायां वा कर्तव्यम्। तर्हि दीक्षणीयेष्टिरपि एका इष्टिः अस्ति, सा पौर्णमास्यां कर्तव्या। तत्र प्रधानभूतः ज्योतिष्टोमः अपि ततः पञ्चमे दिने पौर्णमास्यां कर्तव्यः इति चेत् उभयं तु न सम्भवति। तर्हि किं कुर्मः? दीक्षणीयामेव पौर्णमास्यां कृत्वा ज्योतिष्टोमं पश्चात् कुर्मः, यस्यां तिथौ आपद्यते चतुर्थ्यां वा कुर्मः इत्युक्ते तथा न भवति। अङ्गगुणविरोधे च तादर्थ्यात् इत्युक्ते अङ्गगुणस्य प्रधानगुणस्य च विरोधे अङ्गानां तादर्थ्यात् प्रधानार्थत्वात् प्रधानगुणस्यैव अनुग्रहः कर्तव्यः इति। स्वयम् अङ्गं सर्वं सगुणं जातं, परन्तु अङ्गस्य सगुणत्वसम्पादनेन अङ्गी एव विगुणो जातः। तर्हि सगुणम् अङ्गं विगुणस्य प्रधानस्य कथं वा उपकुर्यात्? अतः तादर्थ्यात् अङ्गानां प्रधानार्थत्वात् प्रधानस्यैव अनुग्रहः कर्तव्यः, कालानुग्रहादिः कर्तव्यः इति तत्र यथा उक्तं, तेन न्यायेन अत्रापि सुष्टकृतादिकं सम्यक् भवतु इति कृत्वा महान् पुरोडाशः कर्तव्यः इति न, प्रधानयागः व्रीहिभिः सम्पद्यताम् इति कृत्वा व्रीहिभिरेव पुरोडाशः कर्तव्यः इति लभ्यते। तद्बाधनम् अनुचितम् इति। अल्पानामपि व्रीहीणाम् उपादानं नाम प्रधानगुणबाधनम् अनुचितम् इति अल्पानामपि व्रीहीणाम् उपादानं प्रतिनिधिपादान्त्याधिकरणोक्तं लभ्यते। षष्ठाध्याये प्रतिनिधिपादः इत्येव एकः पादः अस्ति, तत्र अन्तिमे अधिकरणे इदम् उक्तम्। एवञ्च व्रीहिशास्त्रम् उत्पत्तिशिष्टपुरोडाशेन निराकाङ्क्षयागे प्राप्तिरहितानां व्रीहीणां प्राप्तिं कुर्वत् तन्निर्वाहाय अन्यलभ्य
पुरोडाशप्रकृतिद्रव्यनियमावतरणेऽपि यागाङ्गत्वापरित्यागात् व्रीहीणां पुरोडाशपरिमाणशेषकार्यापर्याप्तौ अपि उपादानं प्रापयति इति प्राप्त्यनुनिष्पादिन्यां प्राप्तावपि एतदुदाहरणं भविष्यति इति अलं प्रसक्तानुप्रसक्त्या। एवं व्रीहिशास्त्रं यद्यपि उत्पत्तिशिष्टपुरोडाशेन अवरुद्धः यागः तदानीं व्रीहीणां प्राप्तिरेव नास्ति, सुतरां प्राप्तिर्नास्ति। एवम् अप्राप्तानां व्रीहीणां प्राप्तिं करोति, तथा कुर्वत् इदं शास्त्रं। परन्तु कथं प्राप्तिं, व्रीहीणां तु प्राप्तिर्नास्ति, प्राप्तिं करोति, परन्तु तन्निर्वाहः कथम् इति चेत् अन्यलभ्य पुरोडाशप्रकृतिद्रव्यनियमा, तदर्थं तन्निर्वाहाय अन्यलभ्य पुरोडाशप्रकृतिद्रव्यनियमे अवतरति। श्रपणविद्याक्षिप्तोपादानक प्रकृतिद्रव्यनियमं करोति, एवं नियमावतरणं करोति चेदपि यागाङ्गत्व अपरित्यागात्, पूर्वं प्रमितं यद् यागाङ्गत्वं पुरोडाशार्थम् अपेक्षितप्रकृतिद्रव्यनियमं करोति चेदपि यागाङ्गत्वं यत् प्रमितं तत्तु नैवापैति। अतः व्रीहीणां पुरोडाशपरिमाणशेषकार्यापर्याप्तौ अपि उपादानं प्रापयति। यागाङ्गत्वबोधनेन इदं कार्यं करोति। अपर्याप्तेष्वपि व्रीहिषु तेषामेव उपादानं कर्तव्यमिति बोधयति इति प्राप्त्यनुनिष्पादिन्यां प्राप्तौ। अन्यलभ्यप्राप्तिः इति व्रीहिशास्त्रस्य अन्यलभ्य नियमपूर्वक प्राप्तिफलकत्वम् इति उक्तं। प्राप्तिफलकत्वं नियमफलकत्वं च इति पूर्वमुक्तमासीत्। इदानीम् अन्यलभ्य इति नास्ति, इदानीं प्राप्त्यनुनिष्पादिन्यां प्राप्तौ अपि एतदुदाहरणं भवति। अनेन शास्त्रेण या प्राप्तिः बोध्यते, यागेषु व्रीहिप्राप्तिः, सा वस्तुतः अप्राप्तानां व्रीहीणां प्राप्तिः। अयं विधिः नास्ति चेत् किं लभ्यते इत्युक्ते साक्षात् पुरोडाशः ग्राह्यः इति लभ्यते। अतः व्रीहीणां साधनत्वं नैव लब्धं सतुषावस्थव्रीहित्वजातिविशिष्टानां व्रीहीणां साधनत्वम् एतद्वाक्याधीनम् इति। प्राप्तिः एतत् प्रयोजनं, प्राप्त्यनुनिष्पादिनी अन्यापि प्राप्तिः अस्ति। अपर्याप्तव्रीहिसत्त्वे व्रीहीणां प्रापणम् इत्यपि अनेन शास्त्रेण क्रियते इति। प्राप्त्यनुनिष्पादिन्यां प्राप्तावपि एतदुदाहरणं भविष्यति इति अलं प्रसक्तानुप्रसक्त्या। प्रसक्तम् अनु प्रसक्तिः प्रवर्तमाना अस्ति, एतावता अलम् इति। परन्तु नन्वस्त्वेवम् इति तदयुक्तम् इति यदुक्तं, ततः आरभ्य खण्डनीयः अंशः उक्तः इति न प्रतीयते। ततः आरभ्य किं स्वाभिमतमेव उक्तम्। यतः एतावता अलं प्रसक्तानुप्रसक्त्या इति समापितं खलु इदं प्रकरणं। पूर्वं तु कपालेषु श्रवयति इत्यस्य उदाहरणं न भवति इत्यादिकम् उक्त्वा तत् समर्थितं। तत्र प्रसङ्गात् यः विषयः आगतः एवं तदपि न सम्भवति इत्यारभ्य अयम् अंशः आगतः। परन्तु तदपि न सम्भवति इत्युक्ते तत् सम्भवति इति अनन्तरं समर्थनीयं खलु, नो चेत् ननु इति नारम्भणीयम्। विषयः सम्यक्, परन्तु न तस्य आरम्भः नन्वस्त्वेवम् इति नारम्भणीयं खलु। अस्तु, ननु इत्यस्य कथं स्वारस्यम् इति। ननु इति तस्य व्रीहिशास्त्रस्य उपादाननियामकत्व, नाम प्रकृतिनियामकत्वं नास्ति खलु। नियामकत्वं पूर्वं भवता उक्तं न सम्भवति तत् इति ननु। तत् ननु इति तत्र कुत्र नन्वस्त्वेवम् इत्युक्ते स्त्वेवं गवालेषु श्रपयति इति विधिरेव उदाहरणं। ननु अत्र यदुक्तम् इति। अस्तु, तर्हि ननु इत्यस्य तदयुक्तम् इति उक्तं चेत् ननु यदुक्तं तदयुक्तं।
तदयुक्तम् ओ, इति ननु इति आरभ्य खलु उक्तम् एवम् उक्त्वा अग्रे समाधातव्यम् प्रायः एतावत्पर्यन्तम् एतद् ग्रन्थं विहाय अस्माभिः ननु इत्यत्र आरम्भः दृष्टः तत्र किञ्चित् प्रश्नः पूर्वपक्ष एव भवति तत्र समाधानं खलु भवेत् नास्ति समाधानम् इत्युक्ते इदमेव स्वाभिमतमेव प्रतीयते अत्र ननु शब्दप्रयोगः किञ्चित् पूर्वम् अदृष्टः अस्ति आचार्याः नमो नमः प्रणमामि। नमस्कारः हा अत्र अरुणाधिकरणे एव हा। यथा सोमक्रयणे यद् वाक्यं वर्तते हा। अरुणया पिङ्गाक्ष्या तादृशगवा इत्यादि तर्हि तत्र अर्थसङ्ग्रहस्य कस्मिन् काश्चित् टीकायां पठितमासीत् गो हृदयादिरूप नाम सोमक्रयणे तादृश्या गो हृदयादिरूप प्रदानेन सोमक्रयणं तर्हि हृदय शब्दस्य तत्र क्या साक्षात् अर्थः ग्रहणीय वा इति शङ्का भवति। न हृदयम् इति नास्त्येव कस्यां टीकायाम् एवम् उक्तम् अत्र अर्थसङ्ग्रहे का कौमुदी तत्र अस्ति किमपि कौमुदी टीका वर्तते न तथा नास्ति साक्षात् गाम् एकहायनीं गां दत्वा नाम एकं हायनं वयः यस्याः एकवर्षीयां गां दत्वा सोमं क्रीणाति समग्रया गवा सोमं क्रीणाति तावदेव न तद्वाक्यं तु मया स्मर्यते तत्र संस्कृतटीकायामपि गोः हृदयादि प्रदानेन हिंदी भाषायां लिखितं गायका किमस्ति तद् कलेजा इति हिंदी भाषायां कलेजा न किञ्चित् अवश्यं तत् प्रेष्यतां पुस्तकं तस्य पुस्तकस्य तत्र चित्रं स्वीकृत्य प्रेष्यताम् सत्यं तर्हि यदा मया पठितं तदा मम मित्रेण किञ्चित् भाषापि कृत्वा कथं गो हृदयादिरूप इति नास्ति सम्यक् नास्ति तथा नास्ति हा तर्हि महोदय अहं प्रेषयामि कालान्तरे प्रेषितम् अस्तु तर्हि अद्य एतावता पाठम् अवसाययामः पुनः श्वः 3 वादने मिलामः।